कैलासे पर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। देवेश परमेशाना सर्वशास्त्रार्थपारगा उपाय मृणनाशस्य कृपया वद साम्प्रतम्। सम्यक् त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। अस्य श्रीऋणहर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिव ऋषिः अनुष्टप्छन्दः। श्रीऋणहर्तृगणपतिर्देवतां गौं बीजं गं शक्तिः गों कीलकं सकलऋणनार्थे जपे विनियोगः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः पट् इति करहृदयादिन्यासः। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम् ब्रह्मादिदेव्यै परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्टौ दौ ब्राह्मणः सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्वितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपस्वाधीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथप्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेणु गणेशो हि पूजितश्च विशुद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं प्रणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मनुः ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नं फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः।
एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मानं प्रियतां व्रजेत्। बृहस्पतिसयोज्ञाने धने धनपतिर्भवेत् अस्त्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितम्। लक्षमावर्तनात् सम्यग्वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। कैलासे पर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। देवेश परमेशान सर्वशास्त्रार्थपारगा उपायमृणनाशस्य कृपया वद साम्प्रतम्। सम्यक् कृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। अस्य श्रीऋणहर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिव ऋषिः अनुष्टप्छन्दः। श्रीऋणहर्तृगणपतिर्देवतां गौं बीजं गं शक्तिः गों कीलकं सकलऋणनार्थे जपे विनियोगः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः पट् इति करहृदयादिन्यासः। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम्। ब्रह्मादिदेव्यै परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्टौदौ ब्राह्मणः सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्भितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपस्वाधीनां वदार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथप्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विशुद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं प्रणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः।
दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मनुः ॐ गणेशऋणं छिन्दि वरेण्यं हुं नं फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मानं प्रियतां व्रजेत्। बृहस्पतिसयोज्ञाने धने धनपतिर्भवेत् अस्त्यैवायुतसंख्याभिः पुरश्चरणमीरितम्। लक्षमावर्तनात् सम्यग्वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। कैलासे पर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। देवेश परमेशाना सर्वशास्त्रार्थपारगा उपाय मृणनाशस्य कृपया वद साम्प्रतम्। सम्यक् त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। अस्य श्रीऋणहर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिवऋषिः अनुष्टप्छन्दः। श्रीऋणहर्तृगणपतिर्देवतां गौं बीजं गं शक्तिः गों कीलकं सकलऋणनार्थे जपे विनियोगः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नं पट् इति करहृदयादिन्यासः। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम्। ब्रह्मादिदेव्यै परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्टौदौ ब्राह्मणः सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्भितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपस्वाधीनां वदार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथप्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विशुद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं प्रणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मनुः ॐ गणेश ऋणं छिन्दि वरेण्यं हुं फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मानं प्रियतां व्रजेत्। बृहस्पतिसयोज्ञाने धने धनपतिर्भवेत् अस्त्यैवायुतसंख्याभिः पुरश्चरणमीरितम्। लक्षमावर्तनात् सम्यग्वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। कैलासे पर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। देवेश परमेशान सर्वशास्त्रार्थपारगा उपायमृणनाशस्य कृपया वद साम्प्रतम्। सम्यक् त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। अस्य श्रीऋणहर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिव ऋषिः अनुष्टप्छन्दः। श्रीऋणहर्तृगणपतिर्देवतां गौं बीजं गं शक्तिः गों कीलकं सकलऋणनार्थे जपे विनियोगः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः पट् इति करहृदयादिन्यासः। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम्। ब्रह्मादिदेव्यै परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्टौदौ ब्राह्मणः सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्भितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपस्वाधीनां वदार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथप्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। भास्करेणु गणेशो हि पूजितश्च विशुद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं प्रणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मनुः ॐ गणेश ऋणं छिन्दि वरेण्यं हुम्नं फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मानं प्रियतां व्रजेत्। बृहस्पतिसयोज्ञाने धने धनपतिर्भवेत् अस्त्यैवायुतसंख्याभिः पुरश्चरणमीरितम्। लक्षमावर्तनात् सम्यग्वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। इति श्रीकृष्णयामलतन्त्रे उमामहेश्वरसंवादे ऋणहर्तृगणेशस्तोत्रम् सम्पूर्णम्।